ॐ जातवेदसे सुनवामसो ममराति यतो निदहाति वेदः स नः परुषधति दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारयानव्यो अस्मा स्वस्तिभिरति दुर्गाणि विश्वा पोश्च पृथिवी बहुला नवृर्वी भवातोकायतनयाय शय्योः विश्वानि नो दुर्गः जातवेदस्यन्धुर्ननावा दुरितातिपर्षीम् अग्ने अत्रिवन्मनसा गृणानो ओस्माकं बोध्यविता तनूनां पृतनाजितगुं सहमानमुग्रमग्निगुं पुवेम परमा सदस्थातु स नः परुषदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः रत्नोषिकमीढ्यो अध्वरेषु सनाच्च होता नव्यस्य सस्यं स्वाञ्च आग्ने तनुवं पिप्रयस्वास्मभ्यं च सौभगमायजस्व गोविरजिष्टमयुजो निषक्तं तवेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमभि संवसानो वैष्णवीन् लोक इहमादयन्ताम् कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयातु। ॐ शान्तिः शान्तिः शान्तिः।